सुखतातं तपोनिधिं ज्ञाताय विष्णुरूपाय ज्ञातरूपाय विष्णवे नमो वै ब्रह्मनिमुनिमातिष्ठाय नमो नमः। अवताराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वविष्णवे। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे नमो विष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच। श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच। किमेकं दैवतं लोके किं वा एकं परायणम् सुमन्तत्वं त्वमर्चन्तः प्राप्नुमानवाशुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं प्रपन्नुच्यते जन्तुर्जन्म संसारबन्धनात्।